अभिवादनमस्मि गवीषद्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। लोकसभाध्यक्षपदाय अद्य नामाङ्कनं प्रस्तोष्यते। एतदर्थं राष्ट्रियजनतान्त्रिकसंयुतिः अद्य स्वप्रत्याशिनः कुर्यात् नामोद्घोषणम्। श्वः भविष्यति अध्यक्षपदाय निर्वाचनम्। केरल-महाराष्ट्रयोः राज्यसभायाः चतुरासनेभ्यः निर्वाचनम् अद्य। महाराष्ट्रविधानपरिषदः च 11 आसनेषु निर्वाचनाय अद्य प्रवर्तेत नामाङ्कनप्रक्रिया। आपत्कालस्य 50तमी जयन्ती अद्य। आपत्कालं विरुध्य भाजपेति दलम् अद्य राष्ट्रव्यापी कार्यक्रमान् समारभेत। कांग्रेस दलीयां संविधानविरुद्धां नीतिं तदवमाननां प्रति लोकान् जागरयेत् भाजपेति दलम्। दिल्ल्युच्चन्यायालयः अद्य मद्यगत नीतिप्रकरणे दिल्ली मुख्यमन्त्रिणः अरविन्द केजरीवालस्य मोचनपरायां याचिकायां निर्णयं श्रावयेत्। उच्चन्यायालयेन एतत्सम्बद्धः निर्णयः सुरक्षितः स्थापितः आसीत्। दिल्लीं समेत्य उत्तरभारतस्य अनेकेषु राज्येषु वृष्ट्या प्रावृषा च औष्ण्यात् अवाप्तः आरामः। ऋतुविभागेन गुजरात, मध्यप्रदेश, झारखंड, बिहार, उत्तरप्रदेश, दिल्ली इत्येतानि समेत्य अनेकेषु राज्येषु अद्य वृष्टेः प्रकाशिता संभावना। इस्राएल देशस्य प्रधानमन्त्री बेंजामिन नेतन्याहुः बन्धकानां मुक्त्यर्थम् आंशिकसहमत्यै सिद्धः। असौ उक्तवान्, हमास समूहस्य विनाशं यावत् प्रवर्तेत युद्धम्। संयुक्तराज्यामेरिकीयः विदेशमन्त्री ब्लिंकन इत्यसौ इस्राएल विदेशमन्त्रिणं लेबनान सीम्नि संघर्षः न वर्धतात् इत्येतदर्थं परामृष्टवान्। भारतेन ऑस्ट्रेलिया दलं 24 धावनाङ्कैः पराजित्य ICC T20 विश्वचषकप्रतियोगितायाः उपान्त्यचक्रे अर्जितं स्थानम्। अफगानिस्तान बांग्लादेशयोः च क्रीडापरिणामेन उपान्त्यचक्रे स्थानभाजः चतुर्थदलस्य भवेत् निर्णयः। अधुना वार्ताः विस्तरेण। 18 लोकसभायाः प्रथमे सत्रावधौ अनेकानि महत्त्वपूर्णकार्याणि सम्पत्स्यन्ते। एतेषु सर्वाधिकं महत्त्वास्पदं कार्यमस्ति लोकसभाध्यक्षस्य चयनं, यद्धि जून मासस्य 26 दिनाङ्के भविष्यति इति निर्धारितमस्ति। इतः पूर्वम् अद्य अध्यक्षपदाय नामाङ्कनपत्राणि प्रपूरयिष्यन्ते। राष्ट्रियजनतान्त्रिकदलपक्षतः लोकसभाध्यक्षपदाय प्रत्याशिनः नामोद्घोषणा अद्य विधास्यते। भवद्भिः अवधेयं यत् भाजपेति दलस्य सांसदः भर्तृहरि महताब इत्येषः साम्प्रतं 18 लोकसभायाः अध्यक्षपदभारम् अस्थायिरूपेण सम्भालयन् अस्ति इति। अजस्रं तृतीयवारं जनादेशमवाप्य प्रधानमन्त्री नरेन्द्र मोदी गतदिने 18 लोकसभायाः सत्रारम्भे लोकसभासदस्यत्वेन शपथवचनं स्वीकृतवान्। इतः पूर्वं यदा प्रधानमन्त्री लोकसभां प्राप्तवान् तदा सदने तदीयं भव्यं स्वागताभिनन्दनं कृतम्। सांसदाः उत्पीठिकाताडनं कृत्वा प्रधानमन्त्रिणः स्वागतं कृतवन्तः। केरल-महाराष्ट्रराज्ययोः 4 राज्यसभासनेषु अद्य निर्वाचनायोजनं निर्धारितमस्ति, यत्र केरलराज्ये 3 आसनेषु अथ महाराष्ट्रे एकस्मिन् आसने मतदानम् अनुष्ठितं स्यात्। भारतीय कम्युनिस्ट पार्टी इत्येतस्य बिनॉय विश्वम इत्येतस्य, मार्क्सवादी कम्युनिस्ट पार्टी इत्येतस्य इलामा रम करीम इत्येषः अथ केरल कांग्रेस दलीय प्रमुखस्य जोस के मणि इत्येतस्य कार्यकालः जुलाई मासस्य प्रथमे दिनाङ्के समाप्तः भवति इति धिया एव उक्तेषु आसनेषु निर्वाचनम् आयोज्यमानमस्ति। तत्रैव ध्येयं यत् प्रफुल्लपटेलस्य पदत्यागपत्रप्रदानानन्तरं महाराष्ट्रस्य राज्यसभासनाय उपनिर्वाचनम् आयोज्यते। निर्धारितप्रक्रियायाः अनुसारं मतदानस्य 1 होरायाः अनन्तरमेव मतगणना भविष्यति। देशे आपत्कालप्रसङ्गस्य 50 वर्षाणि पूर्णानि जातानि। 75-19-तमे वर्षे जातम् आपत्कालं विरुध्य भारतीय जनता पार्टी इति दलम्
अद्य राष्ट्रव्यापी कार्यक्रमस्य आरम्भं कुर्यात्। यदन्तर्गतं कांग्रेस दलस्य अधिनायकवादं संविधानं प्रति कृताम् अवमाननां च प्रकाशयिष्यति। भाजपाध्यक्षः जेपी नड्डा अद्य नवदिल्ली स्थिते भाजपादलीय मुख्यालये लोकतंत्र के काले दिन इति शीर्षकयुतं मुख्यकार्यक्रमं सम्बोधयेत्। भाजपा नेतारः पदाधिकारिणः कार्यकर्तारः च पुरा प्रवर्तितम् आपत्कालं विरुध्य अधिभारतं कार्यक्रमेषु सहभागं कुर्वन्ति। एतदवसरे तत्र तत्र कार्यक्रमेषु इदं विज्ञापयन्ति यत् कथं नाम कांग्रेसदलं संविधानविरुद्धम् आचरणम् अकरोत्, नागरिकान् च अधिकारवञ्चितान् अकरोत् इति। दिल्ल्युच्च न्यायालयः मदिरा नीतिगत भ्रष्टाचार प्रकरणे दिल्ल्याः मुख्यमन्त्रिणः अरविन्द केजरीवालस्य निग्रहणात् मुक्तिपरां याचिकाम् अवलम्ब्य अद्य वादश्रवणं समाचरेत्। राउज एवेन्यू कोर्ट इति न्यायालयेन गुरुवासरे अरविन्द केजरीवालाय निग्रहणात् मुक्तिपरः निर्णयः श्रावितः आसीत्। परं प्रवर्तननिदेशालयः शुक्रवासरे शीर्षन्यायालयसमक्षं गतवान् आसीत्। एतदनन्तरं शीर्षन्यायालयेन अरविन्द केजरीवालाय प्रदत्तः उच्चन्यायालयस्य निर्णयः प्रतिषिद्धः आसीत्। अत्रान्तरे गतदिने शीर्षन्यायालयः गतः अरविन्द केजरीवालः उच्चतमन्यायालयेन त्वरितमुक्तिप्रदानात् निराकृतः। अथ जून मासस्य 26 दिनाङ्के प्रकरणम् अवलम्ब्य वादश्रवणाय कथितः आसीत्। केरल महाराष्ट्रयोः 4 राज्यसभासनेषु अद्य निर्वाचनं संकल्पितमस्ति। येषु केरलराज्यस्य 3 आसनेषु महाराष्ट्रस्य च एकस्मिन् आसने मतदानं भवेत्। भारतीय कम्युनिस्ट पार्टी इति दलस्य बिनॉय विश्वम इत्यस्य, मार्क्सवादी कम्युनिस्ट पार्टी इति दलस्य इलामाराम करीम इत्यस्य, अथ केरल कांग्रेस प्रमुखस्य जोस के मणि इत्यस्य कार्यकालः जुलाई मासस्य प्रथमे दिनाङ्के समाप्तः भवेत्। एतेषु 3 आसनेषु एव निर्वाचनं भवेत्। तत्रैव प्रफुल्लपटेलस्य त्यागपत्रप्रदानानन्तरं महाराष्ट्रस्य राज्यसभासने उपनिर्वाचनमस्ति। निर्धारितायाः प्रक्रियायाः अनुसारं मतदानस्य 1 होरायाः अनन्तरमेव मतगणना भवेत्। अवधातव्यं यत् निर्वाचनाय अधिसूचना जून मासस्य 6 दिनाङ्के प्रकाशिता आसीत्। नीट प्रकरणमालक्ष्य बेडेकर इंस्टीट्यूट ऑफ मैनेजमेंट इति संस्थायाः निदेशकः डॉक्टर नितिनः जोशी उक्तवान् यत् प्रश्नपत्रं परीक्षायाः पूर्वं कथमपि न निर्गच्छेत् इत्येतदर्थं प्रविधीनां सहायता अत्यन्तम् अनिवार्या। अथ मानवहस्तक्षेपः तत्र सर्वथा न्यूनः स्यात् इति। To bring in integrity of the system for such important examination, national level examination should be conducted. Second, we need to bring in more digitalization and reduce human intervention. Third, I feel that systems have to be very robust and they should be process oriented, which will avoid any human intervention again. Fourth, we need to have transparency and ensure that the students who work in very hard, they put in their energy, soul, emotions, they should not suffer in any case. दिल्लीं समेत्य उत्तरभारतस्य अनेकेषु राज्येषु वृष्ट्या प्रावृषा च औष्ण्यात् आरामः अवाप्तः अस्ति। ऋतुविज्ञानविभागानुसारेण आगामिषु 3-4 दिनेषु वा गुजरात, मध्यप्रदेश, झारखंड, बिहार, उत्तरप्रदेश, दिल्ली इत्येतानि समेत्य अनेकेषु राज्येषु अद्य वृष्टेः संभावना प्रकाशिता अस्ति। हमास इत्यनेन समं प्रवर्तमाने युद्धमध्ये इस्राएल देशस्य प्रधानमन्त्री बेंजामिन नेतन्याहू इत्येषः उक्तवान् यत् गाजास्थले बन्धकानां मुक्त्यर्थम् आंशिकसहमतिम् आलक्ष्य तावत्पर्यन्तमेव युद्धविरामाय सहमतिं प्रकटयामि। सः एतदपि स्पष्टं कृतवान् यत् हमास समूहस्य यावत् समूलविनाशनं न भवति तावत् युद्धम् इत्थमेव प्रवर्तिष्यते इति। अत्रान्तरे इस्राएल देशस्य प्रधानमन्त्री सबलम् उक्तवान् यत् गाजास्थले स्थायी युद्धविराममालक्ष्य सः न कथमपि सन्धिं करिष्यति इति।
भारतेन ICC T20 विश्वचषकप्रतियोगितायाः अन्तिमे अष्टशीर्षक्रमिके द्वन्द्वे ऑस्ट्रेलियादलं 24 धावनाङ्कैः पराजित्य उपान्त्यचक्रे स्वीयं स्थानं सुनिश्चितं कृतम्। अत्रान्तरे तावत् अफगानिस्तान बाङ्ग्लादेशयोः च क्रीडापरिणामेन उपान्त्यचक्रे स्थानबाजः चतुर्थदलस्य निर्णयः अपि भवेत्। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।